इयम आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका निधि तिवारी। आदौ मुख्य वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य अस्य मासस्य 30 दिनांके दृश्य श्रव्य परान्तर्जालीय माध्यमेन पञ्चतमे बिम्स्टेक शिखर सम्मेलने भागं ग्रहीष्यति। प्रधानमन्त्री श्वः प्रातः 11 आकाशवाणीतः प्रसार्यमाणे मन की बात इति कार्यक्रमे जनैः सह विचारान् प्रस्तौष्यति। विदेशमन्त्री डॉ एस जयशंकरः अद्य आरभ्य अस्य मासस्य 30 दिनांकं यावत् पञ्चदिवसीयाम् आधिकारिक यात्राम् उद्दिश्य मालदीव श्रीलंका देशौ प्रति प्रस्थास्यति। देशे अन्ताराष्ट्र विमान सेवा अद्य अर्धरात्रितः समारप्स्यते। अपि च जलवायु परिवर्तनं रोद्धुं पर्यावरण संरक्षणाय च अद्य रात्रौ 8:30 9:30 पर्यन्तं अर्थ आवर दिवसः आमानयिष्यते। प्रियाः श्रोतारः, देशे कोविड महामारी संकटं इदानीमपि पूर्णतो न दूरीभूतम्। अतः भवन्तः प्रार्थ्यन्ते यत् कोविड सूच्यौषधं अवश्यमेव स्वीकुर्वन्तु, अनवधानतां नैव आचरन्तु, सहैव सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु, पूर्णं औषधीकरणं स्वीकुर्वन्तु, मुखनासिकावरकं धारयन्तु, सामाजिकदूरतां पालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्रमोदी अस्य मासस्य 30 दिनांके दृश्य श्रव्य परान्तर्जालीय माध्यमेन पञ्चतमे बिम्स्टेक शिखर सम्मेलने भागं ग्रहीष्यति। बिम्स्टेक इत्यस्य प्रवर्तमानः अध्यक्षः श्रीलंका देशः अस्य शिखर सम्मेलनस्य अध्यक्षता करिष्यति। विदेशमन्त्रालयेन एकस्यां वार्तायां विज्ञापितं यत् शिखर सम्मेलनस्य सज्जतायै बिम्स्टेक इत्यस्य वरिष्ठ अधिकारिणां मार्चमासस्य 28 उपवेशनं भविष्यति। तदनन्तरं 29 बिम्स्टेक सम्बद्धानां विदेशमन्त्रिणाम् उपवेशनम् एकम् अपि भविष्यति। सर्वे बिम्स्टेक देशाः सम्प्रति कोरोना महामारीं विरुध्य संघर्षरताः, अथ अन्ताराष्ट्रिय व्यवस्थायां अनिश्चिततायां चिन्तिताः सन्ति। विदेश मन्त्रालयेन समुदीरितं यत् अस्मिन् शिखर सम्मेलने कोरोना सम्बद्धेष् आर्थिक सहयोगेष् इत्यादिषु विषयेषु विशेषरूपेण विचार विमर्शाः समनुष्ठास्यन्ति। एतदतिरिच्य बिम्स्टेक इत्यस्य समूहस्य नेतारः उपवेशनेऽस्मिन् मूलभूत संस्थागत संरचनासु समूहतन्त्रस्य च स्थापनायाम् अपि चर्चा सम्पादयिष्यन्ति। अवधेयास्पदं वर्तते यत् बिम्स्टेक इति आर्थिक सहयोगस्य एकं क्षेत्रीय संघटनम् अस्ति। अस्य समूहस्य स्थापना 1997 वर्षे जाता। अस्मिन् समूहे भारत, बांग्लादेश, भूटान, नेपाल, श्रीलंका, म्यांमार, थाईलैंड देशाः सम्मिलिताः विद्यन्ते। प्रधानमन्त्री नरेन्द्रमोदी श्वः प्रातः 11 आकाशवाणीतः प्रसार्यमाणे मन की बात इति कार्यक्रमे देश विदेशस्थैः जनैः सह स्वविचारान् प्रस्तौष्यति। अस्य कार्यक्रमस्य 78 इयं श्रृंखला आकाशवाण्याः दूरदर्शनस्य च सर्वेषु प्रसारतन्त्रेष् प्रसारयिष्यते। आकाशवाण्याः वार्ता अन्तर्जालपटले अपि न्यूज ऑन एआईआर इति चलदूरभाषीय तन्त्रांशे अपि कार्यक्रमो अयम् उपलब्धो भविष्यति। आकाशवाण्या दूरदर्शनेन सह प्रधानमन्त्री कार्यालयस्य सूचना प्रसारण मन्त्रालयस्य च यूट्यूब वाहिनीषु अस्य कार्यक्रमस्य प्रसारणं भविष्यति। संस्कृत वार्तायाः इदं संस्करणं इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमो अयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र
अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। विदेशमंत्री डॉ एस जयशंकर अद्य आरभ्य अस्य मासस्य 30 दिनांकं यावत् पञ्चदिवसीयां आधिकारिक यात्राम् उद्दिश्य मालदीव श्रीलंका देशौ प्रति प्रस्थास्यति। मालदीव यात्रायाः समये असौ मालदीवस्य अड्डू नगरस्य भ्रमणं तदनन्तरं राष्ट्रपतिना इब्राहिम मोहम्मद सोलिहेन विदेशमन्त्रिणा च अब्दुल्ला शाहिदेन समं चर्चां विधास्यति। विदेशमन्त्री एतदनन्तरं 28 दिनांके श्रीलंकां प्रति गमिष्यति। तत्र अनेन कोलंबो नगरे बिम्स्टेक शिखर सम्मेलने भागः स्वीकरिष्यति। राष्ट्रपति रामनाथ कोविन्दः अद्य मध्याह्ने द्विदिवसीयां उत्तराखण्ड यात्रायां देहरादून नगरं सम्प्राप्तवान्। उत्तराखण्डस्य राज्यपालेन गुरमीत सिंहेन मुख्यमन्त्रिणा च पुष्कर सिंह धामी इत्यनेन देहरादून विमानपत्तन स्थानके राष्ट्रपतेः स्वागतं कृतम्। राष्ट्रपतिना हरिद्वारे दिव्य प्रेम सेवा मिशन इत्यस्य रजत जयन्ती समारोहस्य समापनं सत्रं सम्बोधयिष्यते। देशे अन्ताराष्ट्रिय विमान सेवा अद्य अर्धरात्रितः समारप्स्यते। अवधेयं यत् वर्षद्वयस्यानन्तरालं अस्याः अन्ताराष्ट्रिय विमान सेवायाः परिचालनम् आरप्स्यते। ध्यानास्पदं वर्तते यत् नागरिकोड्डयन मन्त्रालयेन कोविड महामारीं विरुध्य 2020 तमाब्दस्य मार्च मासे नियमिताः अन्ताराष्ट्रिय विमान सेवाः अवरुद्धाः। मन्त्रालयेन प्रोक्तं यत् यात्रायै स्वास्थ्य परिवार कल्याण मन्त्रालयेन निर्गताः दिङ्निर्देशाः सुदृढतया परिपालयिष्यन्ते। भारतीय विमानस्थान प्राधिकरणेन प्रोक्तं यत् अन्ताराष्ट्रिय विमान सेवा सम्बद्धाः वार्तमानिक दिङ्निर्देशाः संशोधिताः। संशोधित दिङ्निर्देशानुसारं यात्रासमये यात्रासनत्रयस्य नियमं संशोध्य चालकदलस्य सदस्येभ्यः पीपीई किट इत्यस्य अनिवार्यता अपि समाप्ता जाता। विमानस्थाने विमानयात्रायां च मुखावरकधारणम् अनिवार्यं भविष्यति। वाणिज्यिक अन्ताराष्ट्रिय विमानसेवासु कल्पितः निलम्बन आदेशः अद्य अर्धरात्रौ समारप्स्यते। राष्ट्रव्यापि कोविडरोधि सूच्यौषधीकरण अभियानान्तर्गतं देशे अद्य यावत् 87,00,000+ 2,00,000+ 100 कोटित अधिकाः जनाः सूच्यौषधं प्राप्तवन्तः। स्वास्थ्यमन्त्रालयेन उक्तवान् यत् देशे विगतासु 24 होरासु 29,00,000+ अधिकानि कोविडरोधि सूच्यौषधानि जनेभ्यः प्रदत्तानि। सहैव 130,000+ जनाः स्वास्थ्यलाभं प्राप्तवन्तः। स्वास्थ्यलाभमितिः 98.75% संजाता। उत्तरप्रदेश प्रशासनेन राज्ये निःशुल्क अन्नाहार योजना आगामि त्रिमासं यावत् संवर्धिता। अद्य मन्त्रिमण्डलस्य प्रथमे उपवेशने अयं निर्णयः निर्णीतः। उपवेशनानन्तरं मुख्यमन्त्री योगी आदित्यनाथेन सम्पादितं यत् अनया निःशुल्क अन्न योजनया राज्यस्य 15 कोटि जनाः लाभान्विताः भविष्यन्ति। इण्डियन प्रीमियर लीग इत्यस्याः क्रिकेट प्रतिस्पर्धायाः 15वां संस्करणम् अद्य मुम्बय्यां समारप्स्यते। प्रथमा प्रतिस्पर्धा चेन्नई सुपर किंग्स कोलकाता नाइट राइडर्स उभयो दलयोः मध्ये मुम्बय्याः क्रीडांगणे वानखेड़े क्रीडांगणे अद्य सायं 7:30 क्रीडिष्यते। अद्य रात्रौ 8:30 9:30 पर्यन्तं अर्थ आवर दिवसः आमानयिष्यते। इति वार्ताः।